जय जगन्नाथ। चलिए मातंगी देवी जिनको भी सूर्य महादशा पढ़ते हैं, जो आईपीएस, आई एडमिनिस्ट्रेटिव, यूपीएससी एवं राजनेता पॉलिटिक्स में सक्सेस होना चाहते हैं, उनको मातंगी देवी का मतलब जो रवि का सूर्य का इष्ट देवी मातंगी है और उनका जो इष्ट देवता वो है राम, रघुपति राघव राजा राम पतित पावन सीताराम। राम जी को जरूर पूजा कीजिए। तो चलिए मातंगी जी का जो स्तोत्र और कवच वो मैं आपको सुनाती हूँ, जो कि आप सुबह सुबह उठ के घर में इनको गाइए और लगा के, आप अगर गा नहीं सकते हैं लगा दीजिए, तो आपको लाइफ सक्सेसफुल होगा। एवं आप अगर जॉब, एडमिनिस्ट्रेटिव, गवर्नमेंट जब ये सब पाना चाहते हैं और आपको सूर्य महादशा, अंतरदशा, प्रत्यंतर दशा भी पड़ा है तो वो बहुत अच्छे से कटेगा। चलिए मैं सुनाती हूँ सूर्य मातंगी देवी जी का कवच और स्तोत्र। श्री मातंगी मंत्रस्य दक्षिणामूर्ति ऋषि विराट छंद श्री मातंगी देवता सर्वकाम सिद्धार्थे मातंगी मंत्र जोप्ये मिरिजोग करन्यास। ओम ह्लीं अंगुष्ठाभ्यां नमः। ओम क्लीं तर्जनेभ्यां स्वाहा। ओम हुं मध्यमाभ्यां वसट। ओम मातंगिने अनामिकाभ्यां हुं। ओम फटकनिष्ठाभ्यां वसट। ओम स्वाहा करतलकरपुष्टाभ्यां फट। अंगन्यास। ओम ह्लीं हृदयाय नमः। ओम क्लीं शिरसे स्वाहा। ओम हुं शिखाय वसट। ओम मातंगे कवचाभ्यां हुं। ओम फट नेत्राभ्यां वसट। ओम स्वाहा करतलकरपुष्टाभ्यां मस्त्यात् फट। ध्यानम। श्यामां शुभ्रा सुबालां त्रिकमलनयनां रत्नसिंहासनस्थां भक्ताभीष्टप्रदात्रीं सुरनिकरकराशव्यकञ्जाङ्घ्रिजुग्मां नीलाम्बुजं सुकान्ति निशिचर निकारण्यदावाग्निरूपां पाशं खड्गं चतुर्भिवरकमलकरै खेटकं चाङ्कुशं च। मंत्र। ॐ ह्रीं क्लीं हुं मातङ्गै फट् स्वाहा। श्री मातङ्गी स्तोत्रम्। ईश्वरोवाच। आराध्य मातश्चरणाम्बुजे ते ब्रह्मादय विस्तृतकीर्तिमापु अन्यपरं वा विभवं मुनीन्द्रापराश्रियं भक्तिपरेण चान्यै। नमामि देवीं नवचन्द्रमौळे मातङ्गिनी चन्द्रकलावतंसाम् आन्माय प्राप्तिप्रतिभातितार्थं प्रबोधयन्तीं प्रियमादरेण। विनर्मदेवस्थिरमौळिरन्त्रै विराजितं ते चरणार्धमिन्देम् आकृतिमाणं वचसां विशुक्लपदां पदापदं शिक्षितनुपुराभ्यां कृतार्थयन्तीं पदवी पदाभ्यामास्फालयन्ती कळवल्लभितां मातङ्गिनी सदृदयान्धिनोमि लीलां सुकासुधनितम्बबिम्बां ताळीदळेनार्पितकर्णभूषां माधिमद्वद्घूर्णितनेत्रपद्मां घनस्तनिं शम्भुवधुन्नमामि तडिल्लताकान्तिमनर्घ्याभूषां चिरेण लक्ष्यं नवलोमराज्यं स्मरामि भक्तं जगतामधीशे बलित्रढ्या तव मधमम्म निरत्पलासु श्रियमावहन्तीं कान्त्यां कटाक्षे कमलाकरणां कदम्बमालिञ्चितकेशपाशां मातङ्गकन्या हृदि भावयामि ध्यायमा रक्तकपलबिम्बं बिम्बाधननीलस्तललामावश्यमालोललीलकमायताख्यं मन्दस्मितं ते वदनं महिषी स्तुत्यार्णया शङ्करधर्मपत्नीं मातङ्गिनीं वाग्देवी देवतां तां स्तुवन्ति जे भक्तियुता मनुष्या परांश्य नित्यमुप्राश्रयन्ति परत्र कैलासतले वसन्ति। इति श्रीरुद्राजमले श्रीमातङ्गी स्तोत्रं समाप्तम्। कवचं। श्रीदेव्य उवाच। साधु साधु महादेव कथयस सुरेश्वर मातङ्गी कवचं दिव्य सर्वसिद्धिकरं नृणां। श्री ईश्वर उवाच। शृणु देवी परख्यामि मातङ्गी कवचं शुभं गोपनीयं महादेवी मौनी जापं समाचरे। ओम अस्य श्री मातङ्गी कवचस्य दक्षिणामूर्ति ऋषि विराट छंद मातङ्गी देवता चतुर्वर्ग सिद्धये पाठे विनियोग। ओम शिर मातंगिनी पातु भुवने सितु चक्षुकी तो डळाकर्ण जुगलं त्रिपुरावदनं मम पातु कंठे महामाया हृदि माहेश्वरी तथा त्रिपुष्पापश्य पातु गुदे कामेश्वरी मम उरुद्वये तथा चण्डी जङ्घजस्य हरप्रिया महामाया पादजुग्मे सर्वाङ्गे शुक्लेश्वरी अङ्गप्रत्यङ्गग चैव सदा रक्षतु वैष्णवी ब्रह्मरन्ध्रे सदा रक्षेत् मातङ्गी नाम संस्थिता ललाटे रक्षय्य नित्यं महापिशाचिनीत नेत्राभ्यं सुमुखी रक्षे देवी रक्षेतु नासिकां महापिशाचिनी पायं मुखे रक्षेतु सर्वदा लज्जा रक्षेतु मां दन्ते चोष्ठी समार्जनी करी चिबुके कंठदेशे तु चकारात्रितयं पुनः सविसर्ग महादेवी हृदयं पातु सर्वदा नाभिं रक्षेतु मां लोला कालिकावतु लोचने उदरे पातु चामुण्डा लिंगे कात्यायनी तथा उग्रतारा गुदे पातु पातौ रक्षतु चाम्बिका भुजौ रक्षतु सर्वाणि हृदयं चण्डभूषणा जिह्वायं पातु रक्षेत् पूर्वे रक्षतु पुष्टिका विजया दक्षिणे पातु मेधा रक्षतु वारुणी। नैऋत्यं सुदया रक्षेत् वायवं पातु लक्ष्मणा। ऐशानं रक्षये देवी मातङ्गी शुभकारिणी। रक्षेत् सुरेशा चाग्नेय बगला पातु चोत्तरे। ऊर्ध्वं पातु महादेवी देवानां हितकारिणी। पाताळे पातु मां नित्यवशिनी विश्वरूपिणी। प्रणवं च तथा माया कामबीजं च कुच्चकं। मातङ्गिनी युञ्जुतास्त्रं बह्नि जाया बधिर्मनु। सार्धैकादशवर्णा साप सर्वत्र पातु मां सदा। इति तें कथितं देवी गुह्याद् गुह्यतरं परं। त्रिलोक्यमङ्गलं नाम कवचं देवदुर्लभं। य इदं प्रपठ्य नित्यं जायते सम्पदालयं। परमेश्वर्यमतुलं प्राप्नुयान्नात्र संशय। गुरुमभर्ष विधिवत् कवच प्रपठेद्यति। ऐश्वर्यसुकवितं च वाक्सिद्धिं लभते ध्रुवं। नित्यं तस्य तु मातङ्गी महिला मङ्गलं चरे। ब्रह्मा विष्णु च रुद्रश्च जे देवासुरसत्तमा। ब्रह्म राक्षस वेताळा ग्रहाद्या भूतजातय। त्वं दृष्टा साधं देवी लज्जायुक्ता भवन्ति ते। कवचं धारयेद्यस्तु सर्वसिद्धि लभेत् ध्रुवं। राजनोऽपि च दासनं षट्कर्माणि च साधयेत्। सिद्ध भवति सर्वत्र किमने बहुर्भाषितैः। इदं कवचमज्ञातं मातङ्गी जो भजेन्नर। अल्पायो निर्धिन्न मूर्ख भवेत्यव न संशय। गुरो भक्ति सदा कार्या कवचे दृढामति। तस्मै मातङ्गिनी देवी सर्वसिद्धिं प्रयच्छति। इति नन्द्यावर्ते उत्तरखण्डे तोरितफलादायिनी श्रीमातङ्गिनी कवचं समाप्तम्।